ओम श्री विष्णवे नमः। अथ श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्निव विनिर्जित्य त्रिलोक्या भुवजे श्रियम् भगवन् सतनममाख्याहि वरवनारायणात्मकम् यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुप्रक्षते नारायणाख्यं वरमाह तदेहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्या सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा संरहोद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हद्यथोरसे मुखे शिरस्यानुपूर्व्याद्दोङ्कारादीनि विन्यसेत्। ओम नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षर विद्यया प्रणवादीयकारान्ता मङ्गल्याङ्गुष्ठपरवसो नृसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये डकारं सियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिच्छो विनिर्दिशेत्। ओम विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमास्यगदेषु चापा पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पायान् नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे सलक्ष्मणोऽभ्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः प्रातनरश्चहासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधुकामदेवाध्ययशीर्षा मां पथि देवहेलनात् देवर्षिवरेह पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयाद् ऋषभो निर्जितात्मां यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रपातोद्धरमावनायोरुकृतावतारः मां केशभोगदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडो नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मधुः गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशो सिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ताल्नरतिग्मनेवे भ्रमत्समन्तात् भगवत्प्रयक्तों दन्दग्धिदन्दग्ध्यरिसैन्यवासो कचं यथा वात्सको हुतासः गदेशन स्पर्शन विस्फुलङ्गे निस्पिण्ड निस्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहश्चूर्णय चूर्णयारेन् त्वं यातु धान प्रमथपेतमात्रे पिशाच विप्रग्रह्य घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारिशैन्या मीशप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्य एव च सरीसृभ्यो दंष्टिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रिकीर्तनात् प्रयान्तो संशयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षत वशेषकृच्छिभ्यो विश्वकसेनः सुनामभिः
सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नासामुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तवानेन सर्वज्ञो भगवान् हरिः यातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वरमनारायणात्मकं विजयस्यञ्जसायेन दंसितो सूर्योथपान् एतद्धारयमाणस्थो यं यं पश्यति चक्षुषां पदा वा संस्पृशेत् सद्यः साधुसात्सा विमुञ्चते न कुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करहे चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौ सा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्रधा स्त्रीभिर्वटो यत्तदुजच्छयः गगनान्यपतत सद्यः सविमारोहवाक्शिरः सा बालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोकलक्ष्मीं बुभुजे विनिर्जित्य ॐ यया गुप्तः सहस्राक्षः सबाहान् नृपुसैनिकान् क्रीडिन्यविनिर्जित्य त्रिलोक्या भुवजे श्रियं भगवंशतनममाख्याहि वर्मनारायणात्मकं यथा तदा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुव्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणुः विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्यां सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा संरहोद्भयागते पादयोर्जानुनोरुर्वो रुदरे हद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिबां करन्यासं ददः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त माङ्गल्यङ्गुष्ठपर्वसो रसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये णकारं शिखियादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तात् सर्वदीक्षो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पासान्नधानोष्टगुणोष्टबाहो जले सुमां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थले सुमाया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेर्दुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदष्टयोन्नेतधरो वराहः रामोद्रिकूटे सुतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधु कामदेवाध्ययशीर्षा मां पतिदेव हेरनात् देवर्षिवर्यः पुरुषार्चनान्तरात्
कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलोग्रात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु वाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रभातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मद्रोग्धन्वा सायं त्रिधामावतु माधवो मां दोषी हृषिकेश उतार्धरात्रे निशीथ एको वधु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष एषो सुधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाति विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मने मे भ्रमत्समन्ताद् भगवत्प्रयक्तो दन्दिग्धरिसैन्यमासो कच्छं यथा वात्सघो हुतासः गदेशन स्परशन विस्फुलङ्गे निष्पिण्ड जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धान प्रमदवेतमात्रे पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिशैन्या मे सप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसचरमच्छद चन्द्रचादय दुषामघोनां हर पापचक्षुषाम् यन्यो भयं गृहेभ्यो भूत्केतिभ्यो नृभ्य एव च सरीसृभेभ्यो दृष्टिभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवन्नामरूपाश्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षदवशेषकृच्छिभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमतः समन्ताद्दन्तरवैर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यतमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसा एनादंसितो सूर्योधवान् एतद्धारयमाणस्थो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधु सात्सा विमुञ्चते नाकुतश्चिदभयं तस्या विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करैः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वनीं तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्तु द्विजच्छयः गगनान्यापतत सद्यः स विमानो हरवाक्सिराः सा बालखिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वाधां स्वामन्वगात् श्रीसुक उवाच य इदं शृणुयात् यो धार्यति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामिधेषुरान् ॐ यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्यविनिर्जित्या त्रिलोक्या भुवजे श्रियां भगवन् सतनमवाख्याहि वर्मनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीसुक उवाच मृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानो प्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिवाणि राचम्या सा पवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्दः सुजिः नारायणमयं वर्मा सन्नहोद्भयागदे पादयोर्जानुनोरुर्वो रुद्रे हद्यथोरसि मुखे स्रस्यानुपूर्व्याद्दोङ्कारादिने विन्यसेत्
ॐ नमो नारायणाय इति विपर्यमथा पिब करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादीयकारान्ता माङ्गल्याङ्गुष्ठपर्वसो नृषेधृते ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रवोर्मध्ये ळकारं शिखियादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं दात् सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्ग्रपदमहापदकेन्द्रपृष्ठे दरारिचरमासिकदेषु चापापासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्समूर्तिर्जातो गणेभ्यो वरुणस्य पासात् स्थलेषु माया पटुवा मनोव्यात्र विक्रमाखेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सुरयोधवारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्नबदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदंष्टयोन्नेतधरो वराः रामोद्रिकोटि सुतविप्रवासी सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नश्चाहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्यय शिरसा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यातशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादभुतात् जनान्तात् बलोगणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रभातु धर्मावनायोरुकृतावतारः मां केशवो गदया भ्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवो वराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रैषः प्रत्योष एषोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान् नरतिग्मणे मे भ्रमः समन्तात् भगवत्प्रयक्तो दन्दग्धि दन्द्यग्धरि सैन्यमासों कच्छं यथा वात्सको हुदासः गदे सनिस्परसन विस्फुलङ्गे निष्पिण्ड निष्पिण्ड जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धान प्रमथ वेत्रमात्री पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारि सैन्यां मे सप्रियक्तो मम छन्दि छन्दे चक्षुंसचरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यभूत् केतिभ्यो नृभ्येव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवन्नामरूपाश्रीकीर्तनात् प्रयान्तु सञ्चयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतवशेषकृच्छिभ्यो विश्वक्सेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु वार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणा यद्लिङ्गाख्या धत्ते शक्तिः समायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्धमधः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंसितो सूर्योधपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधुसात् सा विमुञ्चते नाकुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजितस्यो गृहादिभ्यो व्याघ्रादेभ्यश्चिकरेः चेत्
इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौ सा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्तरथा स्त्रीभिर्व्रतो यत्तुद्विजच्छयः गगनान्यापतत सद्यः स विमानो ह्रवाक्षिराः सा बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामृधेसुरान् यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्निव विनिर्जित्य त्रिलोक्या भुवजे श्रियम् भगवन् सतनममाख्याहि वरवनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुप्रक्षते नारायणाख्यं वरमाह तदेहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्या सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा सन्द्रहोद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हद्यथोरसे मुखे शिरस्यानुपूर्व्याद्दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता मङ्गल्याङ्गुष्ठपरवसो नृसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये डकारं सियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमास्यगदे सुचापा पाशान् दधानोष्टगुडोष्टबाहुः जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽधपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे स लक्ष्मणोऽभ्यात् भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः प्रातनरश्च हासात् दत्तस्त्वयोगादथ योगनाथ पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधुकामदेवाध्ययशीर्षा मां पथि देवहेलनात् देवर्षिवरेह पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्तुपथ्यात् द्वन्द्वात् भयाद् ऋषभो निर्जितात्मां यज्ञश्च लोकादवतात् जनान्तात् बलोगडात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगडात् प्रमादात् कल्किः कलिः कालमलात् प्रपातोद्धरमावनायोरुकृतावतारः मां केशवो गदया प्रातिरभ्यात् गोविन्द आसङ्गवमात्तवेडो नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुरेन्द्रपाणिः देवोपराह्णे मधुः गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः मृत्युस ईशो सिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तालतिग्मनेवे भ्रमत्समन्तात् भगवत्प्रयक्तों दन्दग्धिदन्दग्ध्यरिसैन्यवासो कचं यथा वात्सको हुतासः गदेश निस्परसन विस्फुलङ्गे निस्पिण्ड निस्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहश्चूर्णय चूर्णयारेन् त्वं यातुधान प्रमथपेतमात्रे पिशाच विप्रग्रह्य घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान्
त्वं तिग्मधारा शिवरारिशैन्या मीशप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रछादय दुषामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्य एव च सरीसृभेभ्यो दंष्टिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रिकीर्तनात् प्रयान्तो संशयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभो रक्षद्वशेषकृच्छिभ्यो विश्वकसेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नासामुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः यातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वरमनारायणात्मकं विजयस्यञ्जसायेन दंसितो सूर्योथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषां पदावा संस्पृशेत् सद्यः साधुसात् सा विमुञ्चते न कुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करैः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्रधः स्त्रीभिर्वतो यत्तदुजच्छयः गगनान्यपतत सद्यः सविमारोहवाक्शिरः सा बालखिल्यवचनाद्दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धां स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयातकाले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोकलक्ष्मीं बुभुजे विनिर्जित्य ॐ यया गुप्तः सहस्राक्षः सबाह नृपुसैनिकान् क्रीडिन्यविनिर्जित्य त्रिलोक्या भुवजे श्रियं भगवन् शतनममाख्याहि वर्मनारायणात्मकं यथा तदा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुव्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणुः विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्यां सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा संरहोद्भयागते पादयोर्जानुनोरुर्वो रुदरे हद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिबां करन्यासं ददः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त माङ्गल्यङ्गुष्ठपर्वसो रसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये णकारं शिखियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तात् सर्वदीक्षो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पासान्नधानोष्टगुणोष्टबाहो जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेर्दुर्नपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदष्टयोन्नेतधरो वराहः रामोद्रिकूटे सुतविप्रवासे सलक्ष्म
लक्ष्मणोऽव्याद् भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधु कामदेवाध्ययशीर्षा मां पतिदेवहेरनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलोग्रात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रभातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मद्रोग्धन्वा सायं त्रिधामावतु माधवो मां दोषी हृषिकेश उतार्धरात्रे निशीथ एको वधु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष एषो सुधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाति विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मने मे भ्रमत्समन्ताद् भगवत्प्रयक्तो दन्दिग्धि सैन्यमासो कच्छं यथा वात्सघो हुतासः गदेशन स्पर्शन विस्फुलङ्गे निष्पिण्ड जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धान प्रमदवेतमात्रे पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारिशैन्या मे सप्रियुक्तो मम छन्दि छिन्धि चक्षुंस चरमच्छद चन्द्रछादय दुषामघोनां हर पापचक्षुषाम् यन्यो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्य एव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो होप एव वा सर्वाण्येतानि भगवन्नामरूपा श्रीकीर्तनात् प्रयान्तु सञ्चयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षदुपशेषकृच्छिभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तुपार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ताद्दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसा एनादंसितो सूर्योधवान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधु सात्सा विमुञ्चते नाकुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसामरुधन्वनीं तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्तु द्विजच्छयः गगनान्यापतत सद्यः स विमानो ह्रवाक्षिराः सा बालखिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धां स्वामन्वगात् श्रीसुक उवाच य इदं शृणुयादकाले यो धार्यति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामधेश्वरान् ॐ यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्यविनिर्जित्या त्रिलोक्या भुवजे श्रियां भगवन् सतनमवाख्याहि वर्मनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे
श्रीशुक उवाच मृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानो प्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिवाणि राचम्या सा पवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्मा सन्नहोद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हद्यथोरसि मुखे स्रस्यानुपूर्व्याद्दोङ्कारादिने विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिब करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता माङ्गल्याङ्गुष्ठपर्वसो नृषेधृते ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रवोर्मध्ये णकारं शिखियादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तात् सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्ग्रपदमहापदिकेन्द्रपृष्ठे दरारिचरमासिकदेषु चापापासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्ज्ञातो गणेभ्यो वरुणस्य पासात् स्थलेषु माया वटुवा मनोव्यात्र विक्रमाखेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योधवारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नवदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदंष्टयोन्नेतधरोवराः रामोद्रिकूटे सुतविप्रवासी सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नश्चासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्ययशिरसा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादभुतात् जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रभातु धर्मावनायोरुकृतावतारः मां केशवो गदया भ्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुरेन्द्रपाणिः देवो वराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषे केश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रे ईशः प्रत्योष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान् नरतिग्मने मे भ्रमः समन्तात् भगवत्प्रयक्तो दन्दग्धि सैन्यमासों कच्छं यथा वात्सको हुदासः गदे सनिस्परसन विस्फुलङ्गे निष्पिण्ड जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् त्वं यातु धान प्रमथ वेत्रमात्री पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारि सैन्यां मे सप्रियक्तो मम छिन्दि छिन्दि चक्षुंसचरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यभूत् केतिभ्यो नृभ्येव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवन्नामरूपाश्रीकीर्तनात् प्रयान्तु सञ्चयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतवशेषकृच्छिभ्यो विश्वक्सेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु वार्षदभूषणाः यथा हि भगवानेवां वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नासामुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणा यद्लिङ्गाख्या धत्ते शक्तिः समायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्धमधः समन्ताद्दन्तरबहिर्भगवान् नारसिंहः
प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंसितो सूर्योऽथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधुसात् सा विमुञ्चते न कुतश्चिदभयं तस्या विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्चिकरेः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्तरथा स्त्रीभिर्व्रतो यत्तुद्विजच्छयः गगनान्यापतत सद्यः सविमानो ह्रवाक्षिराः सा बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामृधेसुरान् यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्निव विनिर्जित्य त्रिलोक्या भुवजे श्रियम् भगवन् सतनममाख्याहि वरवनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुप्रक्षते नारायणाख्यं वरमाह तदेहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्या सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा सन्द्रहोद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हद्यथोरसे मुखे शिरस्यानुपूर्व्याद्दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्ता मङ्गल्याङ्गुष्ठपरवसो नृसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये डकारं सियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमास्यगदेषु चापा पाशान् दधानोष्टगुडोष्टबाहुः जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे स लक्ष्मणोऽभ्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः प्रातनरश्चहासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधुकामदेवाध्ययशीर्षा मां पथि देवहेलनात् देवर्षिवरेह पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्तुपथ्यात् द्वन्द्वात् भयाद् ऋषभो निर्जितात्मां यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रपातोद्धरमावनायोरुकृतावतारः मां केशभोगदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडो नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुरेन्द्रपाणिः देवोपराह्णे मधुः गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः मृत्युस ईशो सिधरो जनार्दनः
दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तालतिग्मनेवे भ्रमत्समन्तात् भगवत्प्रयक्तों दन्दग्धिदन्दग्ध्यरिसैन्यवासो कचं यथा वात्सको हुतासः गदेशनिस्परशन विस्फुलङ्गे निस्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहश्चूर्णय चूर्णयारेन् त्वं यातु धान प्रमथपेतमात्रे पिशाच विप्रग्रह्य घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारिशैन्या मीशप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छदचन्द्रछादय दुषामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्य एव च सरीसृभेभ्यो दंष्टिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रिकीर्तनात् प्रयान्तो संशयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतवशेषकृच्छिभ्यो विश्वकसेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः यातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वरमनारायणात्मकं विजयस्यञ्जसायेन दंसितो सूर्योथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषां पदावासंस्पृशेत् सद्यः साधुसात्सा विमुञ्चते न कुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करहे चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्रधः स्त्रीभिर्वटो यत्तदुजच्छयः गगनान्यपतत सद्यः सविमारोहवाक्शिरः सा बालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोकलक्ष्मीं बुभुजे विनिर्जित्य ॐ यया गुप्तः सहस्राक्षः सबाहान् नृपुसैनिकान् क्रीडिन्यविनिर्जित्य त्रिलोक्या भुवजे श्रियं भगवन् शतनममाख्याहि वर्मनारायणात्मकं यथा तदा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुव्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणुः विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्यां सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा संरहोद्भयागते पादयोर्जानुनोरुर्वो रुदरे हद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिबां करन्यासं ददः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता माङ्गल्यङ्गुष्ठपर्वसो रसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये ळकारं शिखियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तात् सर्वदीक्षो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्
ॐ हरिर्विदध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपिष्टे दरारिचरमासि गदेषु चाप पासान्दधानोष्टगुणोष्टबाहो जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्वटव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदष्टयोन्नेतधरो वराहः रामोद्रिकूटे सुतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधु कामदेवाध्ययशीर्षा मां पतिदेव हेरनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलोग्रात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु वाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रभातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मद्रोग्धन्वा सायं त्रिधामावतु माधवो मां दोषी हृषिकेश उतार्धरात्रे निशीथ एको वधु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष एषो सुधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाति विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मने मे भ्रमत्समन्ताद् भगवत्प्रयक्तो दन्दिग्धरिसैन्यमासो कच्छं यथा वात्सघो हुतासः गदेशनिस्परशन विस्फुलङ्गे निष्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् त्वं यातु धानप्रमदवेतमात्रे पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिशैन्या मे सप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसचरमच्छदचन्द्रछादय दुषामघोनां हरपापचक्षुषाम् यन्यो भयं गृहेभ्यो भूत्केतिभ्यो नृभ्य एव च सरीसृभ्यो दृष्टिभ्यो भूतेभ्यो होप एव वा सर्वाण्येतानि भगवन्नामरूपाश्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतु वशेषकृच्छिभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमतः समन्ताद्दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यतमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसा एनादंसितो सूर्योधवान् एतत् धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधु सात्सा विमुञ्चते नाकुतश्चिदभयं तस्या विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करैः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौ सामरुधन्वनीं तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्रधः स्त्रीभिर्वृतो यत्तु द्विजच्छयः गगनान्यापतत सद्यः सविमानो हरवाक्सिराः सा बालखिल्यवचनादस्थीन्यादाय विस्मितः प्राच्य प्राची सरस्वत्यां स्नात्वा धां स्वामन्वगात्
श्रीसुक उवाच य इदं शृणुयादकाले यो धार्यति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यावधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामधीशुरान् ॐ जया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्यविनिर्जित्या त्रिलोक्या भुवजे श्रियां भगवन् सतनमवाख्याहि वरमनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीसुक उवाच मृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानो प्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिवाणि राचम्या सा पवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्दः शुचिः नारायणमयं वर्मा सन्नहोद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हद्यथोरसि मुखे स्रस्यानुपूर्व्याद्दोङ्कारादिने विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिब करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता माङ्गल्याङ्गुष्ठपर्वसो नृषेधृते ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रवोर्मध्ये णकारं शिखियादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधा सविसर्गं फडन्तं तात् सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्ग्रपदमहापदिकेन्द्रपृष्ठे दरारिचरमासिकदेषु चापापासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्जातो गणेभ्यो वरुणस्य पासात् स्थलेषु माया पटुवामनोऽव्यात्र विक्रमाखेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योधवारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्नभदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदंष्टयोन्नेतधरोवराः रामोद्रिकोटे स्वतविप्रवासी सलक्ष्मणोऽव्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नश्चाहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्ययशिरसा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यातशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादभुतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रभातु धर्मावनायोरुकृतावतारः मां केशवो गदया भ्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुरेन्द्रपाणिः देवो वराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रे सः प्रत्योष एषोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तात् नरतिग्मने मे भ्रमस्समन्तात् भगवत्प्रयक्तो दन्दग्धिदन्ध्यग्धरि सैन्यमासों कच्छं यथा वात्सको हुतासः गदे सनिस्परसन विस्फुलङ्गे निष्पिण्ड निष्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धान प्रमथ वेत्रमात्री पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारि सैन्यां मे सप्रियक्तो मम छन्दि छन्दे चक्षुंस चरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्येव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवन्नामरूपाश्रीकीर्तनात् प्रयान्तु सञ्चयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो
रक्षतवशेषकृच्छिभ्यो विश्वक्सेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु वार्षदभूषणाः यथा हि भगवानेवां वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणा यद्लिङ्गाख्या धत्ते शक्तिः समायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमधः समन्तादन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंसितो सूर्योऽथपान् एतद्धारयमाणस्थो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधुसात् सा विमुञ्चते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्चिकरेः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौसा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्तरथा स्त्रीभिर्व्रतो यत्र द्विजच्छयः गगनान्यापतत सद्यः स विमानो ह्रवाक्षिराः सा बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामृधेसुरान् यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्निव विनिर्जित्य त्रिलोक्या भुवजे श्रियम् भगवन् सतनममाख्याहि वरवनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुप्रक्षते नारायणाख्यं वरमाह तदेहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्या सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा सन्द्रहोद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हद्यथोरसे मुखे शिरस्यानुपूर्व्याद्दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्ता मङ्गल्याङ्गुष्ठपरवसो नृसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये डकारं सियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमास्यगदेषु चापा पाशान् दधानोष्टगुडोष्टबाहुः जलेषु वां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे स लक्ष्मणोऽभ्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः प्रातनरश्चहासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधुकामदेवाध्ययशीर्षा मां पथि देवहेलनात् देवर्षिवरेह पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद् ऋषभो निर्जितात्मां यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्
कल्किः कलिः कालमलात् प्रभातोद्धरमा वनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडो नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मधुः गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशो सिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तालतिग्मनेवे भ्रमत्समन्तात् भगवत्प्रयक्तों दन्दग्धिदन्दग्ध्यरिसैन्यवासो कचं यथा वात्सको हुतासः गदेशन स्पर्शन विस्फुलङ्गे निस्पिण्ड निस्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहश्चूर्णय चूर्णयारेन् त्वं यातु धान प्रमथपेतमात्रे पिशाच विप्रग्रह्य घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारिशैन्या मीशप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतिभ्यो नृभ्य एव च सरीसृभ्यो दंष्टिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रिकीर्तनात् प्रयान्तो संशयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभो रक्षतवशेषकृच्छिभ्यो विश्वकसेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नासामुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः यातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ता दन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वरमनारायणात्मकं विजयस्यञ्जसायेन दंसितो सूर्योथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषां पदा वा संस्पृशेत् सद्यः साधुसात्सा विमुञ्चते न कुतश्चिदभयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च करहे चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौ सा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्रधः स्त्रीभिर्वटो यत्तदुजच्छयः गगनान्यपतत सद्यः सविमारोहवाक्शिरः सा बालखिल्यवचनाद्दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धां स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोकलक्ष्मीं बुभुजे विनिर्जित्य ॐ यया गुप्तः सहस्राक्षः सबाहान् नृपुसैनिकान् क्रीडिन्यभिनिर्जित्य त्रिलोक्या भुवजे श्रियं भगवंशतनममाख्याहि वर्मनारायणात्मकं यथा तदा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुव्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणुः विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्यां सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यता शुचिः नारायणमयं वरमा संरहोद्भयागते पादयोर्जानुनोरुर्वो रुदरे हद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्
ॐ नमो नारायणायेति विपर्यमथा पिबाम् करन्यासं ददः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्तां माङ्गल्यङ्गुष्ठपर्वसो रसेदृधे ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रुवोर्मध्ये लकारं शिखियादिशेत् बेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तात् सर्वदीक्षो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापदकेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पासान्नधानोष्टगुणोष्टबाहो जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजमुखादिषु प्रभो पाया नृसिंहो सूर्योऽथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदष्टयोन्नेतधरो वराहः रामोद्रिकूटे सुतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वधु कामदेवाध्ययशीर्षा मां पतिदेव हेरनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धनवन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलोग्रात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु वाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रभातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेडुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवोपराह्णे मद्रोग्धन्वा सायं त्रिधामावतु माधवो मां दोषी हृषिकेश उतार्धरात्रे निशीत एको वधु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष एषो सुधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाति विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मने मे भ्रमत्समन्ताद् भगवत्प्रयक्तो दन्त्यग्धरिसैन्यमासो कच्छं यथा वात्सघो हुतासः गदेशनिस्परशन विस्फुलङ्गे निष्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धानप्रमदवेतमात्रे पिशाच विप्रग्रह घोरदृष्टेन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान् त्वं तिग्मधारा शिवरारिशैन्या मे सप्रियुक्तो मम छिन्धि छिन्धि चक्षुंसचरमच्छद चन्द्रछादय दुषामघोनां हर पापचक्षुषाम् यन्यो भयं गृहेभ्यो भूत्केतिभ्यो नृभ्य एव च सरीसृभेभ्यो दृष्टिभ्यो भूतेभ्यो होप एव वा सर्वाण्येतानि भगवन्नामरूपाश्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतु वशेषकृच्छिभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमदः समन्ताद्दन्तरभैर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यतमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसा एनादंसितो सूर्योधवान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साधु सात्सा विमुञ्चते नाकुतश्चिदभयं तस्या विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्च कर्ह्यचेत्
इमां विद्याम्बुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौ सामरुधन्वनीं तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्तु द्विजच्छयः गगनान्यापतत सद्यः स विमानो हरवाक्सिराः सा बालखिल्यवचनादस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धां स्वामन्वगात् श्रीसुक उवाच य इदं शृणुयादकाले यो धार्यति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यावधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामधीशुरान् ॐ यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडिन्यविनिर्जित्या त्रिलोक्या भुवजे श्रियां भगवन् सतनमवाख्याहि वरमनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीसुक उवाच मृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानो प्रक्षते नारायणाख्यं वरमाह तदीहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिवाणि राचम्या सा पवित्र उदङ्मुखा कृतस्वाङ्गाकरन्यासो मन्त्राभ्यां वाग्दः सुजिः नारायणमयं वर्मा सन्नहोद्भयागते पादयोर्जानुनोरुर्वो रुद्रे हद्यथोरसि मुखे स्रस्यानुपूर्व्याद्दोङ्कारादिने विन्यसेत् ॐ नमो नारायणायेति विपर्यमथा पिब करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता माङ्गल्याङ्गुष्ठपर्वसो नृसेद्धृते ओङ्कारं विकारमनुमूर्धने सकारं तो भ्रवोर्मध्ये णकारं शिखियादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधा सविसर्गं फडन्तं दात् सर्वदिच्छो विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्ग्रपदमहापदिकेन्द्रपृष्ठे दरारिचरमासिकदेषु चापापासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्ज्ञातो गणेभ्यो वरुणस्य पासात् स्थलेषु माया पटुवामनोऽव्यात्र विक्रमाखेवतु विश्वरूपः दुर्गेषु डव्याजमुखादिषु प्रभो पाया नृसिंहो सुरयोधवारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्नबदश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सुदंष्टयोन्नेतधरोवराः रामोद्रिकूटे सुतविप्रवासी सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नश्चाहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्ययशिरसा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यातशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादभुतात् जनान्तात् बलोगरात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रभातु धर्मावनायोरुकृतावतारः मां केशवो गदया भ्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवो वराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रे सः प्रत्योष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान् नरतिग्मने मे भ्रमस्समन्तात् भगवत्प्रयक्तो दन्दग्धिदन्द्यग्धरि सैन्यमासों कच्छं यथा वात्सको हुदासः गदे सनिस्परसन विस्फुलङ्गे निष्पिण्ड निष्पिण्डजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारेन् तं यातु धान प्रमथ वेत्रमात्री पिशाच विप्रग्रह घोरदृष्टेन् नरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयान्
त्वं तिग्मधारा शिवरारि सैन्यां मे सप्रियक्तो मम छन्दि छन्दे चक्षुंसचरमच्छद चन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्येव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो होभ्येव वा सर्वाण्येतानि भगवन्नामरूपाश्रीकीर्तनात् प्रयान्तु सञ्चयं सद्यो एनः श्रेयः प्रदीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभो रक्षतवशेषकृच्छिभ्यो विश्वक्सेनः सुनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु वार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणा यद्लिङ्गाख्या धत्ते शक्तिः समायया तेनैव सत्तमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिच्छुदिच्छोर्दमधः समन्तादन्तरबहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंसितो सूर्योऽथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत सद्यः साधुसात् सा विमुञ्चते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्यो गृहादिभ्यो व्याघ्रादेभ्यश्चिकरेः चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्तरथा स्त्रीभिर्व्रतो यत्र द्विजच्छयः गगनान्यापतत सद्यः सविमानो ह्रवाक्षिराः सा बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वामन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्यामृधेसुरान् ॐ इति श्री नारायण कवचं सम्पूर्णम् ॐ श्री विष्णवे नमः ॐ श्री लक्ष्मीनारायणाभ्यां नमो नमः ॐ श्रीमन्नारायणाय नमः।